ॐ तत्सत्। ॐ श्री विघ्नहर्ते नमः। ॐ श्री गुरुवे नमो नमः। Panchastavi is a peerless hymn of praise addressed to Kundalini. Shielded from the world, it was sitting in the beautiful valley of Kashmir, surrounded by the snow-capped mountain peaks. Kashmir Valley was once said to be a lake known by the name of Sati Sar. Panchastavi is a devotional collection of 5 hymns sung in the praise of Mother Goddess Tripura, the personified absolute Godhead of the world. It is the eternal source of super knowledge, Paravidya, bliss, Ananda, and even this whole cosmic creation. The super marvel, Mahamaya, creates and annihilates this world of sound and sense by the triple attributes of desire, Icha, perception, Gyan, and action, Kriya. Panchastavi contains in it the essence of the tantric non-dualism. As per some scholars, the earliest reference to Panchastavi is found in the Saraswati Kantabharna of King Bhoja, which is thought to be composed between 1030 to 1050 AD. Hence, Panchastavi is composed earlier to it. Saundarya Lahari can be said as a sister volume to Panchastavi. The subject matter of these two compositions being similar, both these might have been composed simultaneously at the time when Kashmir was vibrating with Shaivistic monism, which has all along conceded an edge to Shakti over Shiva. It is said that Shankaracharya became a Shakti worshipper during his stay in Kashmir. The poet has maintained complete silence about his name, time, as well as the lineage in his composition. Our mother, Srimati Gauri Dhar of Habakadal, Srinagar, said that her dad used to chant Panchastavi whole night after lighting a lamp at Kheer Bhavani in front of the deity, Maharagna Bhagavati, for days together. Let's enjoy Panchastavi chanted by our mother, Srimati Gauri Dhar. लघुस्तव प्रथम। ओम नमः त्रिपुर सुंदरी। ऐन्द्रस्य विशरा शनैश्चरति मध्ये ललाटं प्रभां शौक्लीं कान्ति मनोष्णगा रिवशरे शातन्नति सर्वता एषा सौत्रपरा हृदयेदितिर्वो नाशो सदा आचता छिन्द्याना सहसा पदैस्त्रिभिर्गं ज्योतिर्मयी वाङ्मयी या मात्रा त्रिपुषी लता तनलस तंतुस्थिति स्पर्धिनी वाग्बीजे प्रथमे त्यता तव सदा तामन्महे ते वयं शक्ति कुंडलिनी दिवेषु जनन व्यापारबद्धोद्यमा ज्ञात्वैथं न पुनः सप्रशन्ति जननी गर्भेष्वक त्वं नरा दृष्ट्वा स ब्रह्मकार वस्तु सहसा इति व्याहृतं येनाको तव तवुषा अदपि द्वारदे बिन्दुविना प्रेक्षरं तस्यापि ध्रुवमेव
देवि तरसा जाते तवानु गृहे वाचा सूक्ति सुचार सद्रौमुचो निर्याति वक्त्राम्बुजा यत्नित्ये तव कामराजमपर मन्त्राक्षरं निष्कलं तत्सारसतमे वैति विरला कश्चिद्बुधश्चेद्भुवि आख्यानं प्रतिपर शैत्यतपसो यत्कीर्तयन् तो द्विजा प्रारम्भे प्रणवास्पद प्रणीतां नीतोचरन् स्फुटम् यत्सद्यो वचसां प्रभृति कर्णे दृष्टप्रवाहम्बुदे तत्तीर्येकमहं नमामि मनसा तद्बीजमिन्दुप्रभम् हस्तोर्वोऽपि सरस्वती मनगतो जाड्याम्बुवि क्षेत्तये गोशब्दो गिरिवर्तते स्निहितं योगं विना सिद्धिदा एकैकं तव देव बीजमनघं सव्यञ्जना व्यञ्जनं कूटस्थं यदि वा पृथक्क्रमगतं यथवा ततं व्युत्क्रमात् यं यं कामं येन विधिना केनापि वा चिन्तितं जप्तं वा सफली करोति सहसा तं तं समस्तं नृणाम् मामे पुस्तकदारिणीमवैदां साक्षत्रजं दक्षिणे भक्तेभ्यो वरदान् पेशकलरां कर्पूरकुन्दो जलाम् उज्जम्बा भुजपत्रकान्तनयन स्निग्धप्रभा लोकिनी ये तामम्बमनशीलयन्ति मनसा तेषां कवे तं कुतः ये त्वां पाण्डुरपुण्डरीकपटला स्पष्टाभिरामप्रभां सिञ्चन्तीममृतद्रवैरिव शिरो ध्यायन्ति मूर्ध्नि सतताम् आशन्तं विकटस्फुटाक्षरपदा निर्याति वक्त्राम्बुजा तेषां वारिति वा रतिसुरसरि कल्लोललोलो निवत् ये सिन्दूरपरा पुञ्जपीतां तत्तेजसां द्यामिमां मूर्वी चापि विलीन यावकरस प्रस्तारमग्नामिव पश्यन्ति क्षणमप्यनन्यमनसस्ते पशा मनङ्गजर क्लान्तत्रस्तकुरङ्ग शावकदृशो वशा भवन्ति सुपुटम् चञ्चत्काञ्चनकुण्डलां ददराम बद्धकाञ्चीस्रजं ये तां चेतस्तत् गते क्षणमपि ध्यायन्ति कृत्वातिथ्यं तेषां वैषमसु विभ्रमा दहरः स्फारी भवन्तेश्चिरम् आजात्कुञ्जरकर्णता तरला स्थैर्ये भजन्ते श्रियः
आभरित्या शशिखण्डमण्डितजटा जूटाम्रमण्डस्त्रजम् बन्दूकप्रसवारुणाना बरदरां प्रेतासना ध्यासिनी तां ध्यायन्ति चतुर्भुजां त्रिनयनाम् आपीनतुङ्गस्तनी मध्ये निम्नवले त्रयाकिततनुं तथरूपसंवेतये जातोपल्पवरे चिदेकितभुजां सामान्यमात्रे कुले निशेषावनि चक्रवर्तिपदवी लब्ध्वा प्रतापो नता यद्विद्याधरवृन्दितपदा श्रीवत्सरा यो भव देवी त्वच्चरणा भुज प्रणिजा सोऽयं प्रसादोदया चण्डी त्वच्चरणात् भुजार्चनविधौ बिल्वीदलो लुण्ठना तृतीयस्कण्ठककोटिभिः परिचयं येषां न जग्मुकरा ते दण्डाकुश चापकुलिश श्रीवत्समस्याङ्कितः जायन्ते पृथिवी भुजा कथमिवां भुजप्रभयमानिभिः विप्राक्षोनिभुजो विशतदितरे क्षीराजमध्वासवे स्तां देवी त्रिपुरे परापरमयी सन्तर्प्य पूजाविधौ यां यां पार्थयते मनास्थितिरदे यां ते शित एव ध्रुवं तां तां सिद्धिमवाप्नुवन्ति तरसा विघ्नैर्विधिना कृता शब्दानां जननी तमत्रिभुवने वाग्वादिनी तेजसे तत्त्वा केशववासव प्रभृतयोर्व्याविर्भवति स्फुटं लीयन्ते खलु यत् कल्पविरमे ब्रह्मादयस्तेऽपि मे सा त्वां काचित् चिन्त्यरूप महिमा शक्तिपरा गीयसे देवानां तृतीयं त्रयीहुतभुजां शक्तित्रयं त्रयस्वरा त्रैलोक्यं त्रिपदी तपोष्करमथ त्रिब्रह्मवर्णस्त्रया यत्किञ्चित् जगति त्रिधात् नियमतं वस्तु त्रिवर्गात्मकं तत्सर्वं त्रिपुरे नाम भगवत् तन्वेति ते तथा लक्ष्मीराजकुले जया रणभूयि खेमङ्करी मदनी क्रव्याददीपसर्पभाज शबरीं कान्तारदुर्गे गिरौ भूतप्रेतपिशाचं बुकुम्बै स्मृतो महाभैरवीं व्यामोहे त्रिपुरां तरन्ति विपदस्तारां चित्सोल्वै मायाकुण्डलिनी क्रिया मधुमती कलिकला मालिनी मातङ्गी विजया जया भगवती देवी शिवा शाम्भवी शक्ति शङ्करवल्लभा त्रिनयना वाग्वादिनी भैरवी ह्रीं क्लीं त्रिपुरा
परा परमयी माता कुमारीत से। आई पल्लवितय परस्पर युतैर द्वित्रे क्रमाद्यक्षरे कादे ख्यात गते सराद विरथ ख्यातश्चिते तैसरे न मानी त्रिपुरे भवन्ति कलया न्यन्त्यन्त गो ह्यानिते तेभ्योपैरोपत्नि शतसहस्रेभ्यः परेभ्यो नमः। बोधव्यानुपुनं बुधैर्तिरयं कृत्वा मनस्तगतं भारत्यातुप्रत्यनन् मनसा यत्रादिव्रे ते सुपुटम् एकाद्वे त्रिपदक्रमे कचितस्तत्पादसङ्ख्याक्षरे मन्त्रोदारविधिर्विशेषसहिता सत्सम्प्रदायान्विता सावद्यं निर्वैद्यमस् यदि वा किं वा नया चिन्तया नूनं स्तोत्रमिदं पठेषित नरो यस्यास्ति भक्तिस्तैः सञ्चिन्त्यापि सगो तमान्मनिदृढं सञ्जायमानं हठा तद्भक्त्या मुखरीकृतेन रचितं यस्मान्मया वेग्नम्। येते पञ्चस्तव्यां लघुस्तवा चर्चस्तवो द्वितीय। ओम नमः त्रिपुरसुन्दरे। ओम आनन्दसुन्दरपुरन्दरमातृमा आलयं मौलो हठेन नीतं महिषासुरस्य पादाम्बुजं भवतु मे विजयाय मञ्जीरसिञ्चितमनो हरमम्बिकाय सान्दैर्वे ब्रह्मो भुवनाधिपत्य सम्पत्तिकल्पतरुवस्त्रपुरे जयन्ति एते कवेतकुमुद प्रकरावबोध पूर्णेन्दुवस्तैर्जगत् जननी प्रणमा देवी तुति व्यतिकरे कृतबद्धया अस्ते वाचस्पति प्रभृतियो पिजडी भवन्ति तस्मान्निसर्जडिमा कतमो मात्र स्तोत्रं तव प्रपुरतापनपत्कर्तुम् मातस्तथापि भवती व्रता पृच्छेत्ते तुतिमहार नवकर्णधार स्तोत्रं भवांस भवच्चरणारविन्द भक्तिग्रहा किमपि मां मुखरीकरोति सूते जगन्ति भवती विभर्ति जागर्ति तत् खे कृते भवती भवानी मोहं विनयति भवती ऋणदे लीलायुतं जयति चित्रमिदं भवत्या
यस्मिन् मनागपि नमा भुजपत्र गौरी गौरी प्रसाद मधुरं दृश्यमाददासि तस्मिन् निरन्तरमनङ्गशर प्रकीर्ण सीमन्तिनी नयन सन्तत्या पतन्ति पृथ्वीभुजोऽप्युदय न प्रवरश्चितस्य विद्याधर प्रणतिचुम्बितपादपीठ यश्चक्रवर्ति पदवी प्रणयासे एष तत्पादपङ्कजरज कनजा प्रसादा तत्पादपङ्कजरज प्रणिपातपूते पुण्यैर्नल्पमतिभिः कृतिभिः कवीन्द्र क्षीरक्षपा करदकूलहिमा अवदाता कैरेऽपि वापि भुवन तृतीयेऽपि कीर्ति कल्पद्रुम प्रसवकल्पितचेत् पूजा मुद्दीपित प्रीतमा मधुर गीतिं नित्यं भवानि भक्ति उपनीनयन्ति विद्याधरा कनकशैलगुहा गृहेषु लक्ष्मी वशीकरणकर्मणिका विनीना माकर्षवेतिकैर्षसेद्मन्त्र निरन्द्रमोतिमिर क्षुदर प्रदीपो देवी तदं निजनितो जयति प्रसाद देवी तदग्नि नखरत्न भूमयूख प्रत्यग्रमोऽपिकरुचो मुदमोदहन्ति सेवानति व्यतिकरे सुरसुन्दरीणां सीमन्तसीं कुसुमस्तव कायितं ये मूर्ध्नि सुप्रयनदीप्तिदीप्तं मध्ये ललाटममरा युधरश्मिक्षेत्रम् कृष्णकृचुण्डिहुतभो कनिकानुरूपं ज्योतिर्यदेतदिदम् अमृतव स्वरूपम् रूपं तव सुप्रतिचन्द्रमरीचिगौर मालोकते मनसि वागदे वृतं या निस्सीमसु रचना रतनिर्जरेष तस्य प्रसादमधुरा प्रसरन्ति वाच सिन्दूरपाशुपटल चिरतामिवदं तत्ते यशा तुर्रस पिताम्योवीं या पश्यति क्षणमपि त्रिपुरे विहाय व्रीडां मृडां सुदर्शस्तमनु द्रवन्ति मातर्मुहूर्तमपि या स्मरते स्वरूपं लाख्यारस प्रसरतन्तु निवं भवेत् ध्यायन्नन् मनसस्तमनङ्गता ता प्रद्यम्सीं सुभगतगुणं तरुण्यम् योऽयं चकास्ति गगन नवरत्नमिन्दुं योऽयं सुरासुरगुरु पुरुषा
पुराणा यथाममार्गमिदमन्धकृत्सूनश्च देवी तमेव ततदे प्रतिपादयन्ति इच्छानुरूप मनरूपगुणप्रकर्षं सङ्कर्षणे त्वमनुसरेति यदा विवर्षि जायेत स त्रिभुवनैक गुरुस्तदानीं देवा शिवोऽपि भुवन त्रयसूत्रधारा रुद्राणि वेद्रमयीं प्रतिमामिव तां ये चिन्तयन्ति रुनकातिमनन्यरूपां तानेति पशुमलदृशा प्रसवं भजन्ते कण्ठावसत् मृद्वा पुलतास्तरुण्य तथरूपमुल्लसित दाढ्यमपुष्प रक्ता उद्भावमेन मदनदैवतमक्षरं या तं रूपहीनमपि मन्मथ निर्विशेष आलोकयन्तिर्नितम्बुबरा तरण्या ज्ञाताश्रयमवतीर्न इमाशुरवी मालामलद्युतिर्कल्पशमान् सेन तस्या विलम्बमन्वैद्यमनन्तकल्पम् अल्पैर्दिने सृजसुन्दरिवाग्विलासम् आदारमारुतनिरोधवशीन् येषां सिन्दूररञ्जितसरोज गुणानुकारी तीव्रं हृदे सुप्रतिदेवि वपुस्तदीयं ध्यायन्ति ता निःसमीहितसिद्धसा आद्या तामेन्दवीमिव कलामनुलावदे एष उद्भासितां वरतलामवलोकयन्ता सद्यो भवानि सुधिया कवयो भवन्ति तां भावना हितधियां पुलकामदेनु तां व्यापिनीति समना यतिकुण्डलीति तां कामिनीति कमलेति कलावतीति तां मालिनीति ललितेति पराजितेति देवी स्तवन्ति विजयेति जयेतुमीति ये चिन्तयन्ति ऋणमण्डलमयवर्ति रूपं न तमां नव्यावकपङ्कपिङ्गं तेषां सदैव कुसुमा युधवान् वक्षस्थला मृगदृशो वशगा भवन्ति उत्तप्ते हेमरुचिरे त्रिपुरे पुनीः चेतश्चिरन् तनमगौ गवनं मुनीः कारागृहे निगडवन्दनपीडितैश्च तत्सं श्रुतोजितमे निगडास्तुटन्ति शर्वाणि सर्वजन वन्दितपादपद मे पद्मचद छवि विडम्बितनेत्रलक्ष्मी निष्पापमूर्तिजनमा नसराजहंसि हंसि तमापदम् एकविदां जनयस्य तथरूपैकनिरूपन
प्रणीतो बन्धुदृशोस्तद्गुण ग्रामाकर्म नरागिता श्रवणयोस्तत्संसृति चेतसि तत्पादार्चन चातुरी करयुगे तत्कीर्तनं वाचि मे कुत्रापि तत्सुपासन विस्मृता मे देवि मा शम्यतु उद्दामकां परमार्थ सरोजषण्ड चण्डदितिमुपासित षट्प्रकार मोहदीपेन्द्र कदनोदितबोध सिंह लीला गुहां भगवती त्रिपुरां नमामि गणेश वटकस्तुता रतिसहायिका मानिता सम्रारिवर विष्ठरा कुसुमबान मानेर्युता अनंग कुसुमा दिव्य परिवृता त्रिसिद्धस्त्रिवी कदम्बवन मध्यगा त्रिपुर सुंदरी पातु नः ब्रह्मेन्द्र रुद्र हरिश्चंद्र सहस्र रश्मि स्कंद पानन हुताशन वंदिताय वागीश्वरी त्रिभुवनेश्वरी विश्वमाता अंतर्बहिष्ट कृत संस्थितिये नमस्ते या स्तोत्रमेतत् अनुवासरमीश्वराय श्रेयस्करं पठति वा विद्वा शृणोति तस्यैप्सितं फलति राजविरीडिते स जायेत् स प्रीतमो हरिखेनेक्ष नाना इति पंचस्तवं चतुस्तवो द्वितीय समाप्त घटस्तवस्तृतीय ओम नमः त्रिपुर सुंदरे देवी त्र्यंबकपत्नी पार्वती सती त्रैलोक्य माता शिवे शर्वाणि त्रिपुरे मृडानि वरदे रुद्राणि कात्यायनी भीमे भैरवी चण्डीशर वरिकले कालक्षये शूलिनी तत्पादप्रणतान् ननिन्य मनसा पर्याकुलान् पाहि नः उन्मत्ता इव सग्रा इव विष व्यासक्तमूर्च्छा इव प्राप्त प्रौढमदा इवातिविरह ग्रस्ता इवार्ता इव ये ध्यायन्ति शैलराजतनया धन्यास्तमयेक्रा घृता सत्यक्तोपाधि विवृद्धराग मनसो ध्यायन्ति वामब्रुवा देवी तां सक्रदेवया प्रणमति क्षोणीव्रतस्तं नमः राजन्म सुभ्रद अग्निपीठ विलटत कोटिछटा यस्तामर्चति सूर्चते सुरगणे या स्तौति स स्तूयते यस्तां ध्यायति तं सम्राट् विदुरा ध्यायन्ति वामब्रवा ध्यायन्ति क्षणमपि त्रिपुरे हृदयेतां लावण्य यौवनदनैरपि विप्रयुक्ता
ते स्फुरन्ति ललिता यत लोचनानां चित्तैकवितलिखित प्रतिमा पुमां सा एतं किं नु दृशा पिबामित विषाम्यासाङ्गमं निजे किं वां निगलामिनेन सहसा किं वै कथा आश्रे तस्येथं विवशो विकल्पघटना भूतेन योषीजना किं तद्यन्न करोति दे हृदये यस्य तमा वर्तसे विश्वव्यापिनी यद्वदीश्वर्यते स्थानाव अन्याश्रया शब्दाशक्तिरिति त्रलोकजननी तयैव तथस्थिते इत्थं सत्यपि शक्नुवन्ति यद्विमा क्षुद्रारुजो बाधितुं तद्भक्तानपि न शक्नोषि सरुषा तद्देवि चेत्रं महः इन्द्रोर्मध्यगतां मृगां सदृश छायामनो हारिणी पाण्डुत्फुल्लसरोरुहा सनगतां स्निग्धप्रदीपच्छविं वर्षन्तीममृतं भवानि भवतीं ध्यायेति ये देहिनः ते निर्मुक्तरुजो भवन्ति विपदा रोचन्ति तान् दूरता पूर्णेन्दुशकलैरिवातिबहलै पीयूषपूरैरिव क्षीराब्दे लहरी बरैरिव सुधा पङ्कजपिण्डैरिव प्रालेयैरिव निर्मितं तव वपु दायन्ति ये श्रद्धया चिन्तान्तर्निमिता चितापविशदस्ते सम्पदं विव्रती ये संस्मरन्ति तरलां सहसोल्लसन्ति तां ग्रन्थिपङ्चकविदं तरणाकशो न रागार्णवे बहला रागिणीमज्जयन्ति कृत्स्नं जगद्धरते चेतसतान् मृगाक्ष दाक्षारस सनपितपङ्कजतन्तुतन्वी मन्ता संरत्यनुदिनं भवती वाणी यस्तं स्मरप्रतिमं प्रतिमास्वरूपा नेत्रैर्फलैर्मृगदृशो दृशमर्चयन्ति स्तुमस्तं वाचमव्यक्तं हिमकुन्देन्दुरुचिषं कदम्बमालां बिभ्राणाम् आपादत तल्लम्बिनी मुरलीन्दोषितपङ्कजासनगतां प्रालेयपाण्डोतिषु वर्षन्तीममृतं सरोरुभो वक्त्रेऽपि रन्ध्रेऽपि च अच्छिन्ना च मनोहरा च ललिता चातिप्रसन्नापि च तामेव स्मृतां स्मरार्यदयिते वाक् सर्वतो वल्गति ददाति इष्टान् भोगान् क्षपयति रिपून्हन्ति विपदो दैत्यादीन् व्याधीन् शमयति सुखानि प्रतनुते हठादन्तर्दुःखं दलयति विनष्टित विरहं सकृद्याता देवी
किमिव निर्वैद्यं न करुते। यस्तां ध्यायति वेति विन्दति जपत्यालोकते चिन्तय। तिन्वेति प्रत्यपद्यते कलयति स्तोत्याश्रयत्यर्चति। यश्च त्र्यम्बकवल्लभे तव गुणा न कर्णयत् यादरात्। तस्य शीर्ण ग्रहादुपैति विजयस्तस्यागतो धावति। किं किं दुःखं धनुजदलिनी क्षीयते न स्मृताय। का कीर्ति कुलकमलिनी ख्याप्यते न श्रुताय। का सिद्धि सुरवर्णते प्राप्यते न अर्चिताय। कं योगं तयन चिनुते चित्तमालम्बिताय। ये देवी दुर्धरकृतान्तमुखं तरस्था। ये काली कालगणपाल नितान्तबद्धा। ये चण्डी चण्डगुरु कल्मष सिन्धु मग्ना। स्थान्यावस मोचीयसे तारयसि स्मृतैव। लक्ष्मी वशीकरणचूर्ण सहोदराणि तत्पादपङ्कजरजां सुचिरं प्रयजन्ति। यानि प्रणाममिलिता निननां ललाटे। लुम्पत्यदैव लिखिता निन्दुरक्षराणि। ह्रीं मुडा किमियं रथैव तपसा देहा परे किल्छते। यद्यैर्यज्ञैर्वा बहुदक्षिणे किमितरे रिक्तिक्रियं ते ग्राह्य। भक्ति चेत विनाशिनी भगवती पादद्वयी सेव्यता। निद्रामृत हातपत्र सुभगा लक्ष्मी पुरो धावती। याचे न कंचन वञ्चयामि। सेवे न कंचन निरस्तसमस्त दैन्यम्। सुलक्षणं वसे मधुरमद्य भजे वरस्त्रीं। देवी हृदये सुप्रतिमे कुलकामधेनु। शब्द ब्रह्ममयी स्वच्छे देवी त्रिपुर सुंदरी। यथाशक्ति जपं पूजां ग्रहण परमेश्वरी। नन्दन्त साधका सर्वे विनश्यन्तु विदूषका। अवस्था शाम्भवी मेस्तु प्रसन्नोस्तु गुरु सदा। दर्शनात् पापशमनी जपान मृत्यु विनाशिनी। पूजिता दुख दौर्भाग्य हरा त्रिपुर सुंदरी। नमामि यामिनी नाथ लेखालंकृत कुंतलां। भवानी भव संताप निर्वापन सुदानदी। मंत्रहीनं क्रियाहीनं विधिहीनं च यद्गतं। तया तत्क्षमतां देवी कृपया परमेश्वरी। कीर्तिषु पंचदशं घटस्थो तृतीया समाप्ता। ॐ अम्बस्तवा चतुर्था। ॐ त्रिपुर सुंदरे। ॐ यामामनन्ति मुनयः प्रकृतिं पुराणी। विद्येत्यां क्षतिरे शिवदो वदन्ति। तामरर्दपल्लवितशङ्कररूपमुद्रां देवीमनन्ति शरणं प्रपद्ये।
अम्बस्तवेषु तव तावद्कर्त्रकानि कुण्ठीभवन्ति वचसामभिखुन्फनानि डिम्बस्य मे कृतिरसावसमञ्जप्सापि वात्सल्यनिघ्नहृदया भवती दिनोति व्योमेति बिन्दु ऋतिना द्वयतीन्दुले एका रूपेति वा भवतनु ऋतिमात्रके ती निश्चन्दमान सुखवो दुसदा स्वरूपा विद्योतसे मनसि भाग्यवतां जनानाम् आविर्भवत्पुलकसन्ततिभिः शरीरे निश्चन्दमान सलिलैर्नयनैश्च नित्यं वाग्भिश्च गदपदाभिरुपासते पादौ तां भुवने श्रुतैव धन्य वक्त्रं यदुद्धतमवेष्टते भवेत्यास्तुभ्यं नमो यदपि देवी शिरा करोति चेतश्च यतै परायणमम्बतानि कस्यापि कैरपि भवन्ति तपो विशेषे मूलालवालकोरा दुदिता भवानि निर्वेदिषत्सरसया नितडे लतेव भूयोऽपि तत्र विशस्द्रव मण्डलेन्दु निश्चन्दमा अनपरमा मृततोयरूपा दग्धं यदा मदनमेकमनेकदा आते मुग्धा कटाक्षविद्र कुर्यां चकार दत्ते तदा ब्रवति देवि ललाट नेत्रं सत्यं प्रिये मुकुली प्रतमिन्दुमौली अज्ञातसम्भवमना कलितान्ववायु भिक्षुं कपाल नमवा समवादिति इयं पूर्वं कर ग्रहणमङ्गलतो भवेत्या शम्भुं कये बुबुदे गिरिराज कन्ये चर्माम्बरं च शवभस्मविलेपनं च भिक्षाटनं च नटनं च परेत् भूमौ वेतालसं हतिपरे गृहीता शम्भो शोभां बिभर्ति गिरिजे तव साहचर्या कल्पोपसं हरणकेलिषु पण्डितानि चण्डानि खण्ड परिशोरपिता डवानि आलोकनेन तव कोमलितानि मातर्लाशात्मना परिणमन्ति जगत् विभूति जन्तोर्पश्चं तनो सति कर्मसामि निशेषपाशपटल क्षुद्र निमेष कल्याणिदय शिकटाक्षसमाश्रयेण कारुण्यतो भवशिशां भव वेददीक्षा
मुक्ता विभूषणवती नव्य द्रुमाभा यश्चेतसे सुभ्रष्टा रक्ते संध्या एकासैव भुवन त्रयसुन्दरीणां कन्दर्पतां वृजितपञ्चशरीं विनापि ये भावयन्ति मृत्वा शिबिरं सुजालै राप्यायमान भुवना ममृते चरीं तां ते लङ्घयन् ननु मातर लङ्घनीयां ब्रह्मादिभिः सुरवरैरपि काल कक्षाम् या सपाटिका गुणपुस्तककुण्डिका अड्यां व्याख्यासमुदितकरां शरदिन्दुषु उभ्रां पद्मासनां चरदये भवतीमुपास्ते माता सविष्वक्वितार्किक च वर्ति बरहावतंस युतबर बरकेशपाशां गुंजावली कृतघनस्तनार शोभां श्यामां प्रभा अलवदन सुकुमार हस्तां तामेव नो निशवरीं शवरेशजायाम् अर्धेन किं नवलता ललितेन मुक्ते कृतं विभो परशुमर्दमिदं तयेति आलीजने परिहासवचांसि मन्ये मन्दस्मितेन तव देवि जडी भवन्ति ब्रह्मांड बुद्ध कदम बक्सं कलोयम मायोदधीर विविध दुख तरंग माला आश्चर्यं जिटति प्रलयं प्रया अति तत्व्यानसं तत्महा बड़वा मुखा नु दाक्षायणी कुटिलेति ग्वा नीति कात्यायनी कमलेति कलावतीति एकासति भगवती परमार्थतोऽपि संदृश्यसे बहुविधा ननु नर्तकी आनन्दलक्षणमना हतनां निधि ईश नादात्मना परिणतं तव रूपमी ईशे प्रत्यङ्मुखेन मनसा परिचीयमानं संशन्ति नेत्र सलिले पुलकैश्चदन्या तं चन्द्रिका शिशिननेग्म रुचो निचेष्टं तं चेतनास पुरुषे पवने बलं तं साधुतास सलिले शिखिनी तं उष्मा निस्सारवे तटकिलं तदते यदीश ज्योतिषीयदिव्य चरन्ति यदन्तरेशं सूते पयांसि यदयर्धरणीं च दैते यथवाति वायुरन्लो यदुदरचरास्ते तत्सर्वमम्ब तव केवलमागेव संकोचमेच्छसि यदा गिरिजे तदा
वाक्तर्कयोस्तमस् भूमिर्नाम रूपं यथवा विकाससंपया यदा तदानीं तत्नाम रूप गणना सुग्रीववन्ति। भोगाय देवी भवतीं कृतना प्रणम्य भ्रूं किङ्करी कृतसरोजग्रा सहस्रा चिन्तामणि प्रचयकल्पितकेलिचले कल्पद्रुमोपवन एव चिरं रमन्ते। हन्तुं तमेव वशी तदनीनमीचे संसारताप अखिलं दय्यापशु न वैकतनी किरणसम अतिरेव शक्ता धर्मं निजं शमितं निजेव वेष्ट। शक्ति शरीरमदि दैवतमन्तरा आत्मा ज्ञानं क्रियाकरणवा संजालमे इच्छा ऐश्वर्यमा यतनमा वर्णानि च तं किं तन्न यत् भवसि देवि शशां मौले। भूमौ निर्वृत्तिरुदिता पैसे प्रतिष्ठा विद्यानले मरति शान्ति रतीत शान्ति व्योमनीतिया किल कला कलयन्ति विश्वं तासां विदूरतरमं पदं तदीयम्। यावत् पदं पदसरोजिगं तदीयं नाङ्गीकरोत् हृदयेषु जगत् शरण्ये तावत् विकल्पजटिला कुटिलप्रकारा तर्कग्रहा समीनां प्रलयं नयान्ति। यद्देवयान् पुत्र्यान् विहारमेके कृत्वा मना करणमण्डलसार्वभौमं यानि निवेश तव कारणपञ्चकस्य पर्वाणि पार्वती नयन्ति निजासनतं। स्थूलासुमूर्तिषु मही प्रमुखासु मूर्ते तस्याष्टनापि तव वैभवम्बये ईशा पत्या गिरामपि न शक्यते वक्तुं सा सेतुता किल मयि ते क्षितव्यम्। कालाग्निकोट ऋचम्बुषडद् शुद्धा बाप्ला वनेषु भवति अमृतोग्रवेष्टं श्यामां घटस्तन्तटा सकलीकृतौ च ध्यायन्ते जगतां गुरुवो भवन्ति। विद्यां परां किञ्चितं वरं केचि आनन्दमे किञ्चित् कतिचेश्च मायां त्वं क्षमां हुरपरे वयमामनां साक्षात् पारकरणां गुरुमूर्तिमे वलयदलनीलं बर्बरस्निग्धकेशं प्रस्तुतरकुचभारा कान्तकान्तावलग्नं किमिह बहुविरुक्तस्तत्स्वरूपं परं न सकलभुवनमाता सन्ततं सन्निधत्ताम्।
यते पञ्चस्तवं चतुर्था अम्बस्तव समाप्त। ॐ सकलजननीस्तव पञ्चमः। ॐ त्रिपुरसुन्दरी। ॐ अजानन्तो यान्ति खेमविषम् अन्योन्यकलहे रमीमाय ग्रन्थो तव परिलुठन्तासमयना जगन्मात जन्म जरबैतमा कोमुदिवयम् नमस्ते कुर्वाणा शरणमुपयामो भगवती वचस्तर्कागम्य सरसपरमानन्दविभव प्रबोधाकाराय द्वितीयतुलेतनी लोत्पलरुचे शिवाय राजाय सतनभरविनमा सततं नमो यस्मै कस्मै च न भवतु मुग्धाय महर्षि लुठद्गुञ्जा हारस्तनभरन मन्मथ लतिका मुदञ्च वरमाम्बा कनगुनित नीलोत्पलरुचिं शिवं पार्थ त्राण प्रवनमृगया कारगुणितम् शिवाम् अन्वयान्तीं शबरमहमन्वेमि शबरी मिथाकेशा केशी प्रदननिधना तरकघटना बहुश्रद्धा भक्ति प्रणयविषया चाप्त विद्या प्रसीद प्रत्यक्षी भवगिरिसुते देहि शरणं निरालम्बं चेता परिलुठते पारिप्लवमिदम् शुनाम्बा बहुनिर्वा खरहरिषदो वा यदर्शनं कदा केन केति कच्चिदपि न कश्चित् कलयति अमुष्मिन् विश्वासं विजिहि ममानाय वपुषि प्रपद्येथा चेता सकलजननी मेव शरणम् अनादन्ता वेद प्रणयरसि कापि प्रणयिनी शिवासा श्रीयत्वं परिणये विदौ देवी गृहिणी सावित्री भूतानाम् अपि यदद्भूषे तनया तदेतत् संसार प्रणयनमा नाटकसुखम् ब्रुवन्ते के तत्त्वं भगवति सदन्ये विदुरस परे माता प्राहुस्तव सदन्येषु कवया परे नैतत् सर्वं समविदधते देवी सुधिया सुत एतत् वनमाया विलसितमशेषं ननु शिवे तडित्कोटिज्योतिर्दितिदलित षड्ग्रन्थिगहनं प्रवेष्टं सादारं पुनरपि सुधा वृष्टिवपुषा किमपेष्टात्रिशत् किरणसकलीभूतमनीशं भजेदाम श्यामं कुचभरनतं भरभरकचम् चतुष्पत्रान्ता
षठदल भग पटान्तस्त्रिबलिया सुप्रहत विद्युत वाहिनी दुमन तियुताब दितियुते षडशम भित्पादो दशदल मथ द्वादश दल कलाशं च दयशं गतवती नमस्ते गिरिसुते कुलं केचित् प्राहुर्वपुरकुलमन्ये तव बुधा परे तत् संवेदं समविदधते कौलमपरे चतुर्नाम पेषां परिकिमपि प्राहुरपरे महामाय तत्तं तव कथममि निश्चिन् महे षडाधार ज्ञानी प्रलय रवि कोटि प्रतिरुचा रुचा भस्मीकृत्य स्वपद कमल प्रविशिरसां चितन्वान शैवं किमपि वपुरिन्दीवर रुचि कुचाभ्याम नम्रा शिवपुरस्कारो विजयते प्रियङ्गुषामाङ्गी रुणतरवसा किसलया समन्मीलन मुक्ता फलबहुल नैपैत्य कुसुमा स्तनद्वन्द्वस्फार तबक नमितां कल्पलतिकां सकदायन तस्तां ददति शिव चिन्तामणिपदम् प्रकाशानन्दाभ्यां विदितचरीमध्यपदवी प्रविशेतत् बन्धं रविशशिसमाख्यं कवलयन् प्रविशोर्ध्वं नादं लयदहन भस्मीकृतकुला प्रसादात्ते जन्तु शिवमकुलमम्ब प्रविशति षडाधार वरतैर परिमितमन्त्रो मे पटलय चलन्मुद्रा फेनैर्बहुविदल सदैवत शिशे क्रमस्रोतो विस्तुं वहसि पर नादामृत नदी भवानी प्रत्यग्रा शिवचिदमृताभि प्रणयिनी महीपाथो वहिनी श्वसन विदात मेन्दुर्वी वपुर्भिर्ग्रस्तांशः रपितव कियानम्ब महिमा अमून्या लोक्यन्ते भगवति न कुत्रा पिनतराम् अवस्थां प्राप्तानि तयतु परम व्योम वपुषि मनुष्यास्तिर्यश्चो मरुत इति लोकत्रयमिदं भवाम्बोधौ मग्नं त्रिगुणलहरीं कोटिलुठितम् कटाक्ष चेदत्र कचन तव माता करुणया शरीरी सद्योऽयं व्रजति परमानन्दतनुताम् कलां प्रज्ञा माजां समयमनुभूतिं समरसां गुरुं पारं परियं विनयमुपदेशं शिवकथां प्रमाणं निवानं परमतिभूतिं परगुहां विधिं विद्या माहु सकलजननी मेव मुनया प्रलीनेशा
दोगे तदनुविरते बिन्दुविभवे ततस्तत्त्वे चाष्ट दनिभिरनुपदिन्युपरते श्रुते शाक्ति पर्वण्यनुकलित चिन्मात्र गहना स्वसंवित्तिं योगी रसयति शिवाख्यां परतनुम् परानन्दाकारा निरवधि शिवैश्वर्यवपुषम् निराकार ज्ञान प्रकृतिम् अन्वच्छिन्न करुण सवेत्रीं भूतानां निरतिशय दामा सपदपदां भवो वा मोक्षो वा भवतु भवती मे भजताम् जगत्काये कृत्वा तमपि हृदये तश्च पुरुषे पुमांसं बिन्दुस्थं तमपि परनादाख्यगहने तदेतत् ज्ञानाख्ये तदपि परमानन्दविभवे महाव्योमाकारे तदनुभवशीलो विजयते विदे विद्ये वेदे विविधसम ये वेदजननी विचित्रे विश्वादे विनयसुलभे वेदकुलिके शिवागे शीलस्थे शिवपदवदानि शिवनिधे शिवे मातर्मह्यं तैवितरभक्तिं निरुपमा विधेर्मुण्डं रत्वा यद्करुतपात्रं करतले हरिं शूलप्रोतं यद्गमयिदं सा भरनताम् अलं चक्रे कण्ठं यदपि गरले नाम्बगिरीशा शिवास्थाय शक्तेस्तदिदमखिलं ते विलसितम् विरिञ्चाख्या माता सृजसि हरिसंज्ञा तमवसि त्रिलोकीं रुद्राख्या हरसि विदधासि शरदशां भवन्ति सादाख्या शिवयसि च पाशोदलिनी तमेवैका भवसि कृतवेदर्गिरिसुते मुनीनां चेतोभिः प्रवर्तितकाशा यैरपि मना अशक्य संस्पृष्टं चकितचकितैरं सततं श्रुतीनां मूर्धाना प्रकृतिकठिना कोमलतरे कथं ते विन्दन्ते पदकिसलये पार्वतीपदम् तदेदल्ली नित्या अमृतसरितं पाररहितां मलोत्तीर्णा ज्योत्स्ना प्रकृतिमगुण ग्रन्थिमहना गिरां दूरा विद्या भविनतकुचां विश्वजननी अपरियन्तां लक्ष्मीम् अभिदधति सन्तो भगवती शरीरं चित्यम्बा प्रभृतिरचितं केवलमिदं सुखं दुःखं चायं कलयति पुमान् चेतनयति सुपुटं जानानोऽपि प्रभवति न देहि रहितुं शरीराहङ्कारं तव समय बाह्यो गिरिसुते पिता माता भ्राता सुहृदनुचरा सद्मगृहिणी वपुपुत्रो मित्रं
धनमपि यदा मां विजयति तदा मे बिन्दाना सपदि वै मोहान्ध तमसं महाजोत्स्ने मातर्भवकर्णया सन्निधिकरी सुतादक्ष साधो किल सकलमातस्तमोद्भू सदोषं तं हित्वा तदनु गिरिराजतनया अनादन्ता शम्भोर्पृथगपि शक्तिर्भगवती विवाह जाया सीतः चरितं वेत्ति तव कनास्तदीप्तीनां रविशिशिकृशानुप्रवृत्तया परं ब्रह्म क्षुद्रं तव नियतमानन्दकनिका शिवादे खित्यन्तं त्रिवलयतनो सर्वमुदरे तवास्ते भक्तस्य शुभ्रशिहृदि चित्रं भगवती तया यो जानीते रचयति भवते सततं तयेवैच्छत्यम्ब तमसि निखिला यस्य तन्वा गताशाम्यं शम्भोर्वहति परमं व्योम भवति तथाप्येवं हित्वा विहरति शिवस्येति किमिदम् पुरा पश्चादन्तर्बहिर्परिमेयं परिमितं परं स्थूलं सूक्ष्मं सकुलमकुलं गुह्यमगुह्यम् दवीयो निधीया सदसदित विश्वं भगवतीं सदा पश्यं त्याग्यां वहसि भुवन क्षोभजननी मयूखा पूष्णीव ज्वलनइव तद्दीप्तिकणिका पयोदो कल्लोल रतिहितमहिं नीव वृषिता तुदेत्योदित्याम्ब तयि सह निजस्तत्त्वककुलैर्भजन्ते ततोगा वृषममनुकल्पं परिवशा विदुर्विष्णुर्ब्रह्मा प्रकृतिरनुरात्मा दिनकरा स्वभावो जैनेन्द्रा सुगतमुनिराकाशमनिल शिवाशक्तिर्चेति श्रुतिविषयितां तामुपगतां विकल्पैर्विस्ताम् अभिददति सन्तो भगवतीम् प्रवेशेशं मार्गं सहजदय्या दैशिकदृशा षडदोदां तोग क्षुद्रगणना तीर्थकरुणा परानन्दकारा सपदि शिव यन्तीमपि तनुं समात्मानं धन्या चिरमुपलभन्ते भगवती शिवस्त्वं शक्तिस्त्वं तमसि समया तं समयिनी तमात्मा तं दीक्षा तमयमनिमादिर्गुणगणा अविद्या तं विद्या तमसि निखिलं तं किमपरं पृथक् तत्तं ततो भगवति न वीक्षा महिमे असंख्ये प्राचीनैर्जननि जननैर्कर्मविलया गते जन्मन्यन्तं गुरुवपुषमासादिगिरिशम् अवाप्याज्ञं शैवीं क्रमतनुरपेतं विदितवान् नयेयं त्वत्पूजा स्तुतिविरचिने नैव दिवसम् यच्छठपत्रं कमलमुदितं
तस्या कर्ण्य काख्या योनिस्तस्या पृथ्वीमुदरे यथोंकार पीठम् तस्मिन्नन्ता कुचवर्णतां कुण्डलिता प्रवृतां श्यामाकारां सकलजननीं सन्ततं भावयामि। भुवि पयसकृशानो मारुतेखे शशाङ्के सवितरि यजमाने पृष्ठदा शक्तिरेका वहति कुचवराभ्यां याविनम्रापि विश्वम् सकलजननी सा त्वं पाहि मामित्यशम् सकलजननी सा त्वं पाहि मामित्यशम्। ॐ इति श्री पञ्चस्तवं सकलजननीस्तव पञ्चमं समाप्तम्।